ॐ सहस्राशीरेखा पुरुखाः सहस्राक्षाः सहस्रपाता स भूमिं सर्वतस्पृत्वात्या तिष्ठद्दासाङ्गोलं पुरुख एवेदग् सर्वं यद्भूतं यच्चाभाव्यम् ऊताम्रेतत्वस्ये सानो जदन्नेनातिरोहति एतावानस्यामाहिमातो जियायांश्च पुरुखाः पादस्य विषवा भूतानि दस्यामृतं देवी त्रिपादूर्ध्व उदयेत् पुरुखाः पादस्येह भवत् पुनः तातोऽव्युखवं व्यक्रामत्सासन नासने हवि ततोऽविराडजायत विराजो अधिपुरुखाः स जातो अतियार्च्याता पश्चाद्भूमिमथ पुराः तस्माद्यजियात् सर्वभूताः सम्भृतं पुरेखादाज्यं पाशुंस्तांश्चक्रे यवियानारण्याग्राम्याश्चादे तस्माद्यजियात् सर्वभूत अरेचाः सामानि जजईरे छन्दांसि जजईरे तस्माद्याजुस्तस्मादाजायात तस्मादस्वा आजायन्ता जे केच भायादाताः गावो हजईरे तस्माज्जाता आजा वायाः तञ्जजियं बारेः प्रोक्षन् पुरुखं जातामग्राताः तेन देवा आयजन् तसाद्या अरेखायश्चारे जत्पुरुखं वियादादो कातेधाव्या कल्पायन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुरा जन्याः क्रेताः ऊरुतादस्या जद्वैश्याः पद्भ्याग्शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रद्वायुश्च प्राणश्च मुख दग्निरजायत नाभ्या आसीदत् तारिच्छीर्षणोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रस्तथा लोकान् अकल्पयन् जत्पुरुषेणः विख देवादिज्यमतन्वत वसन्तोऽस्यासि दाज्यं ग्रीक्म इद्मः सारद्धविः सप्तास्यासन् पारिधाय स्त्रीः सप्तासामेधाः क्रेताः देवादयजयन् तन्वाना अवदनन् पुरुखं पाशुं जजयेन जजयामायजन्त देवास्ता निधम्मान् पुरथमान्यासन् ते हनकं महिमानः सचन्तत्र पूर्वे साद्याः सन्ति देवाः अध्याः सम्भुरेताः पुरेथिव्यै रासाच्च विषवाकन् मालाः समावर्ताताग्रे तस्य त्वष्टा वेदाद्रूपामे
ते तन्नमर्त्यस्य देवत्वमाज नामग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव वेदित्वाति मृत्युमिति नान्यः पन्थ विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यति धीरास्तस्मिन् हतस्थुर्भुवन निव्यसव जो देवेभ्य आतपति जो देवानां पुरोहितः ऊर्ध्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्माय रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न दृष्ट्वैवं ब्राह्मणो विद्यात्तस्य देव आसन्नवासे श्रीश्च ते लक्ष्मीश्च पत्न्या बाहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनव्यात्तम् ऋषणन्निखाडामम् इखाडा सत्पालो कम् इखाडा हरि ओम। सभी को राधे राधे। आपको वीडियो अच्छी लगी हो तो सब्सक्राइब करें, लाइक करें और कमेंट करें और शेयर करें।